नमस्ते मित्रों, मैं हूं चिराग भोगैता और आज हम देखने वाले हैं जी सेट का 2023 का संस्कृत का पेपर। प्रश्न नंबर 1, तद्दोषौ शब्दार्थौ सगुणौ अनलंकृति पुनः क्वापि अस्मिन् काव्यलक्षणे अनलंकृति इत्यत्र का विभक्तिः किं च वचनम्? आंसर है ऑप्शन बी, प्रथमा विभक्ति द्विवचनम। नेक्स्ट क्वेश्चन, भर्तृहरिणा सृष्टि प्रक्रियायां स्वीकृतं दर्शनम्? आंसर है ऑप्शन सी, विवर्तवादः। नेक्स्ट क्वेश्चन, हरिरलम् इत्यत्र रिक्तस्थानस्य पूर्तये समुचितः विकल्पः अस्ति? आंसर है ऑप्शन 2, दैत्येभ्यः। नेक्स्ट क्वेश्चन, भू इ स्य मिप् अत्र मिपि परतः अंगसंज्ञा भवति। आंसर है ऑप्शन सी, भू इ स्य इत्यस्य। नेक्स्ट क्वेश्चन, आबन्तात् सर्वनाम्नः परस्याः डिद्विभक्तेः आगमो भवति। आंसर है ऑप्शन डी, स्यात्। नेक्स्ट क्वेश्चन, नादीचि सूत्रेण निषेधो भवति। आंसर है ऑप्शन सी, पूर्वपरयोः स्थाने पूर्वसवर्णदीर्घरूपस्य एकादेशस्य। नेक्स्ट क्वेश्चन, स्थानिवदादेशौ नल्विधौ इत्यस्मिन् अनल्विधिः इति समासे अधोलिखितो विग्रहो नास्ति। आंसर है ऑप्शन 2, अले विधिः। क्वेश्चन नंबर 8, भार्या राज्ञः पुरुषो देवदत्तस्य अत्र राज्ञः पुरुषः इत्यत्र समासो न भवति, यतः ऑप्शन 2, अत्र राज्ञः पुरुषः इत्यत्र सामर्थ्यं नास्ति। नेक्स्ट क्वेश्चन, भसंज्ञकस्य अंगस्य लोपकारकं सूत्रम् अस्ति। आंसर है ऑप्शन 1, आतो धातोः। नेक्स्ट क्वेश्चन, चेयम् इत्यत्र गुणविधायकं सूत्रम् अस्ति। ऑप्शन 2, सार्वधातुकार्धधातुकयोः। क्वेश्चन नंबर 11, अधोलिखितानाम् आधारीकृत्य समुचितं विकल्पं चिनुत। इसका आंसर है ऑप्शन सी, शालिनी, एकादशाक्षराणि, स्रग्धरा एकविंशत्यक्षराणि, मंदाक्रांता सप्तदशाक्षराणि, द्रुतविलंबितं द्वादशाक्षराणि। क्वेश्चन 12, तपः स्वाध्यायेश्वर प्रणिधानानि। ऑप्शन डी, क्रियायोगः। किं नामोच्यते अथर्ववेदस्य ऋत्विजः? ऑप्शन 1, ब्रह्मा। सत्कार्यवादः केन दर्शनेन सम्बद्धः? आंसर है ऑप्शन 1, सांख्येन। अशोकस्य गिरनारशिलालेखः कस्यां लिपौ वर्तते? ऑप्शन 1, ब्राह्मी लिपि। क्वेश्चन नंबर 16, मम्मटानुसारं काव्यप्रयोजनेषु सद्यः परिनिवृत्तः इत्यत्र निवृत्तिपदस्य कः अर्थः? ऑप्शन बी, आनन्दः। क्वेश्चन नंबर 17, क्वेश्चन नंबर 17, कुशिकसगरस्योल्लेखः कुत्र प्राप्यते? ऑप्शन सी, बुद्धचरिते। क्वेश्चन नंबर 18, विश्ववारा का अस्ति? ऑप्शन सी, उषाः। क्वेश्चन 19, ऋक् 1.25 इत्यस्मिन् सूक्ते क्षत्रस्त्रियः कस्य विशेषणम् अस्ति? सी, वरुणस्य। अधोलिखितेषु वेदपुरुषस्य घ्राणं किम्? ऑप्शन सी, शिक्षा। क्वेश्चन नंबर 21, ऋक् प्रातिशाख्यानुसारम् अधोलिखितेषु किं सन्ध्यक्षरम्? ऑप्शन डी, ऐ। क्वेश्चन नंबर 22, अकथितं च इति कीदृशं सूत्रम् अस्ति? ऑप्शन सी, संज्ञासूत्रम्। क्वेश्चन नंबर 23, अहं ब्रह्मास्मि इति महावाक्यं वर्तते। D बृहदारण्यकोपनिषदि। Question number 24। अष्टौ नाट्ये रसाः स्मृताः कस्य उक्तिरियम्? ऑप्शन सी भरतमुनेः। क्वेश्चन नंबर 25। नारदीय शिक्षा कस्य वेदस्य शिक्षा वेदांगम् अस्ति? आंसर है सामवेदस्य। 26। निम्नलिखितेषु का कृतिः महाभारताधारिता नास्ति? आंसर है प्रतिमा नाटकम्। क्वेश्चन नंबर 27। मौर्यवंशस्य वर्णनं कस्मिन् पुराणे श्रूयते? आंसर है विष्णुपुराणे। क्वेश्चन नंबर 28। एतेषु शुद्धं वाक्यम् अस्ति? आंसर सी धर्मं विना सुखं नास्ति। नेक्स्ट क्वेश्चन। पादस्याविर्भवन्तिमवनतिमवनेः रक्षतः स्वेरपातैः अस्मिन् पद्यांशे छन्दः निर्दिशत। आंसर है स्रग्धरा। नेक्स्ट क्वेश्चन। षड्विध सन्निकर्षेषु नास्ति। समवेत संयुक्त सन्निकर्षः। नेक्स्ट। महनीया महानुभावाः भवन्ति सूक्तिः इयं कुतः? आंसर है ऑप्शन डी नलचम्पूतः। नेक्स्ट क्वेश्चन। आचार्य कुन्तकेन कतिविधा कविव्यापारवक्रता वर्णिता? आंसर है ऑप्शन 1 षड्विधा। अधोदत्तेषु किं काण्डं रामायणे प्रक्षिप्तं मन्यते? आंसर है ऑप्शन बी युद्धकाण्डम्। क्वेश्चन नंबर 34। क्रियाशक्तिमान कार्यरूपः। आंसर है ऑप्शन बी प्राणमय कोशः। नेक्स्ट क्वेश्चन। बाह्येन्द्रियाणां तद्व्यतिरिक्तविषयेभ्यो निर्वर्तनम्। आंसर है ऑप्शन सी दमः। नेक्स्ट क्वेश्चन। रज्जुविवर्तस्य सर्पस्य रज्जुमात्रत्वम्। ऑप्शन बी अपवादः। नेक्स्ट क्वेश्चन। सांख्यमतानुसारेण प्रत्ययसर्गस्य भेदाः कति? Option C 50। Next question. विश्वनाथमते काव्ये अलङ्काराः कथं विराजन्ते? ऑप्शन बी कटककुण्डलादिवत्। नेक्स्ट क्वेश्चन। भरतस्य नाट्यशास्त्रे कति रसदोषाः प्रदर्शिताः? Option D 13। Next question. अनुमितिवादप्रस्थाने चित्रतुरगन्यायं प्रस्तौति। ऑप्शन बी शङ्कुकः। क्वेश्चन नंबर 41। नयुक्तमनभिवाद्य गुरून् गन्तुं वेणीसंहारे पञ्चमे अङ्के कस्येयम् उक्तिः? ऑप्शन 1 भीमस्य। याज्ञवल्क्यस्मृतौ व्यवहाराध्याये कति दिव्यप्रयोगाः उल्लिखिताः? Option C 5। Question number 43। हर्षस्य बांसखेड़ा ताम्रपत्राभिलेखः कुत्र प्राप्तः? आंसर है ऑप्शन डी शाहजहांपुरतः। क्वेश्चन नंबर 44। ऐहोल शिलालेखः कस्यास्ति? ऑप्शन सी पुलकेशिन् द्वितीयस्य। नेक्स्ट। प्रयागस्तम्भलेखस्य निर्माता कः? ऑप्शन बी समुद्रगुप्तः। कार्यावस्थाः भवन्ति सी 5। क्वेश्चन नंबर 47। उत्तररामचरिते नदी देवता का? Option 1 Murla. Question number 48। दुरवगाः गतिर्देवस्य रत्नावल्यां चतुर्थे अंके कस्येयमुक्तिः? ऑप्शन बी उदयनस्य। क्वेश्चन नंबर 49। कौटिल्यमते कति विद्याः विद्यन्ते? ऑप्शन सी चतस्रः। क्वेश्चन नंबर 50। अलङ्कारो हि नारीणां क्षमा तु पुरुषस्य वा इति कुतः? ऑप्शन ए रामायणात्। नेक्स्ट क्वेश्चन। यस्मात् पुरा हि अनति इदं पुराणम् इति कस्य वचनम्? ऑप्शन ए वायुपुराणस्य। क्वेश्चन नंबर 52। यास्कमते नामलक्षणं किम्? ऑप्शन ए सत्त्वप्रधानानि नामानि, सत्त्वप्रधानम्। क्वेश्चन नंबर 53। कस्मै देवाय हविखा विधेम इति मन्त्रः कस्मिन् सूक्ते वर्तते? ऑप्शन बी हिरण्यगर्भसूक्ते। नेक्स्ट क्वेश्चन। सत्यं वद धर्मं चर स्वाध्यायन्मा प्रमदः कुत्र प्राप्यते? ऑप्शन डी, तैत्तिरीयोपनिषदि। क्वेश्चन नंबर 55, काशिकावृत्तेः प्रणेतारौ कौ? ऑप्शन बी, वामनजयादित्यौ। क्वेश्चन नंबर 56, दधामि इत्यत्र धा धातोः धकारस्य दकारपरिवर्तनं कस्य ध्वनिनियमस्योदाहरणम् अस्ति? ऑप्शन बी, ग्रासमानमहोदयस्य। नेक्स्ट क्वेश्चन, च इति वर्णः अस्ति? ऑप्शन सी, तालव्यः। क्वेश्चन नंबर 58, सांख्यमते प्रमाणमिष्टम्? ऑप्शन 1, त्रिविधम्। क्वेश्चन नंबर 59, कादयो मावसाना वर्णाः भवन्ति? कादयो मावसानाः स्पर्शाः। Option B. Question number 60, विशेषसंज्ञा विनिर्मुक्तः समासः नाम? ऑप्शन सी, केवल समासः। नेक्स्ट क्वेश्चन, ब्राह्मीलिपेः उद्वाचने प्रथमां सफलतां प्राप्तवान्? Option C, James Prinsep. Next question, उदात्तात् परस्य अनुदात्तस्य परिवर्तनं किम्? क्वेश्चन का आंसर है ऑप्शन ए, स्वरितः। नेक्स्ट क्वेश्चन, चीनी भाषा कस्मिन् भाषावर्गे समावेशम् अर्हति? ऑप्शन सी, अयोगात्मक भाषा वर्गे। नेक्स्ट क्वेश्चन, हरि एतौ इत्यत्र किं सन्धिरूपं युक्तम्? ऑप्शन डी, हरि एतौ। पितरौ इति समस्तस्य पदस्य लौकिकं विग्रहवाक्यं किम्? ऑप्शन बी, माता च पिता च। नेक्स्ट क्वेश्चन, हरेव इत्यत्र सन्धिविग्रहः कः? ऑप्शन डी, हरे अव। नेक्स्ट क्वेश्चन, अभवतम् इत्यत्र किं कर्तृपदं युक्तम्? ऑप्शन बी, युवाम्। नेक्स्ट क्वेश्चन, शब्दः नाम? ऑप्शन डी, प्रतिपदार्थको लोके ध्वनिः। नेक्स्ट क्वेश्चन, भर्तृहरि ग्रन्थत्वेन न परिगणीयते? ऑप्शन बी, शिवदृष्टिः। नेक्स्ट क्वेश्चन, सिद्धे शब्दार्थसम्बन्धे इत्यत्र सिद्धशब्दः? ऑप्शन सी, नित्यपर्यायवाची। क्वेश्चन नंबर 71, ग्राह्यत्वं ग्राहकत्वं च कस्य द्वे शक्ति इति उक्तम्? ऑप्शन बी, शब्दस्य। क्वेश्चन नंबर 72, देवासः इत्यत्र का विभक्तिः किं च वचनम्? आंसर है ऑप्शन बी, प्रथमा बहुवचनम्। क्वेश्चन नंबर 73, राष्ट्राभिवर्धनम् इति सूक्तस्य ऋषिः कः? आंसर है ऑप्शन सी, वसिष्ठः। क्वेश्चन नंबर 74, रथिकाश्वारोहम् इह द्वन्द्वश्च प्राणितुर्यसेनाङ्गानाम् इति सूत्रेण किं विधीयते? आंसर है ऑप्शन सी, एकवद् भावः। नेक्स्ट क्वेश्चन, उपाध्यायाद् अधीते अत्र अपादानसंज्ञा विधीयते अनेन सूत्रेण? आंसर है ऑप्शन सी, आख्यातोपयोगे। क्वेश्चन नंबर 76, विश्वंभरा इति विशेषणेन ऋषिणा का स्तूयते? ऑप्शन सी, पृथिवी। नेक्स्ट क्वेश्चन, त्रेतायां किं परिमिति मनुना उक्तम्? ऑप्शन बी, ज्ञानम्। नेक्स्ट क्वेश्चन, ऋग्वेदे जीरदानुः इति कस्य विशेषणम्? ऑप्शन ए, पर्जन्यस्य। नेक्स्ट क्वेश्चन, नाध्यास्यन्ति व्यपगतशुचस्त्वामपि प्रेक्ष्य हंसाः अस्मिन् पद्यांशे अलङ्कारः अस्ति? ऑप्शन सी, विशेषोक्तिः। नेक्स्ट क्वेश्चन, विश्रुतचरितानुसारं पुण्यवर्मणः अनन्तरम् अवनिमध्यतिष्ठत्? Option C, Anantavarma. Question number 81, द्वयोः छन्दसोः मेलनेन निष्पद्यते? ऑप्शन बी, उपजातिः। क्वेश्चन नंबर 82, काव्यस्यात्मा स एवार्थः इत्यनेन अभिप्रेतः अस्ति? ऑप्शन सी, रसादिध्वनिः। नेक्स्ट क्वेश्चन, काव्यस्यात्मा ध्वनिः इति इत्यंशे आत्मा शब्दस्य विवृतये सम्यक् पदम् अस्ति? ऑप्शन बी, तत्त्वम्। नेक्स्ट क्वेश्चन, षाड्मातुरः इत्यत्र द्विगुः वर्तते? ऑप्शन बी, तद्धिते विषये। Question number 85। पश्पशायां व्याकरणस्य प्रयोजनरूपेण किं न पठितम्? ऑप्शन सी मोक्षः। नेक्स्ट् क्वेश्चन्, प्राकृतः वैकृतश्च कस्य द्वौ प्रकारौ इति उक्तम्? ऑप्शन ए ध्वनेः। नेक्स्ट् क्वेश्चन्, सर्वज्ञं ब्रह्म जगतः कारणं नान्यत् किमपि इति बादरायणेन केन सूत्रेण प्रतिपादितम्? आंसर है ऑप्शन ए श्रुतत्वाच्च। नेक्स्ट् क्वेश्चन्, अप्यनामयमस्य प्रजापालकस्य मातुः इति को वक्ति उत्तररामचरिते? आंसर है ऑप्शन सी जनकः। अधोनिर्दिष्टेषु समूहबाह्यं निष्कासयत। इसका आंसर है ऑप्शन डी बौद्धम। नेक्स्ट क्वेश्चन, महीयांसः प्रकृत्या मितभाषिणः इत्युक्तिः कस्य? आंसर है ऑप्शन डी माघस्य। क्वेश्चन नंबर 91, पंपा सरोवर वर्णनं रामायणस्य कस्मिन् काण्डे अस्ति? ऑप्शन सी किष्किन्धा काण्डे। नेक्स्ट क्वेश्चन, वर्णेकरविरचितं काव्यम् अस्ति? आंसर है ऑप्शन सी शिवराज्योदयम्। क्वेश्चन नंबर 93, अभूत अभूतां रिक्तस्थानं पूरयत। आंसर है ऑप्शन सी अभूवन्। क्वेश्चन नंबर 94, क्लेशकर्म विपाकाशयैरपरामृष्टः पुरुषविशेषः ईश्वरः। अस्मिन् योगसूत्रे व्यासभाष्यानुसारं कर्म इत्यत्र कर्माणि कानि? आंसर है ऑप्शन 1 कुशलाकुशलानि। क्वेश्चन नंबर 95, नाट्यं रूपकम् इति कथ्यते? ऑप्शन सी नटे रामाद्यवस्थारोपात्। क्वेश्चन नंबर 96, विश्वामित्र नदी सूक्ते श्रुतं नदी नाम किम्? Option C Shutudri. Next question, अक्षसूक्तस्य ऋषिः कः? आंसर है ऑप्शन डी कवश एलुषः। क्वेश्चन नंबर 98, जीवाजीवाख्ये द्वे तत्त्वे स्तः इतीदं मतम् अस्ति? ऑप्शन बी आर्हतानां। क्वेश्चन नंबर 99, नैषधकाव्ये भूजानिः इत्यस्य कः अर्थः? ऑप्शन डी भूपालः। अन्तिमः प्रश्नः, अहो दुरन्ता बलवद्विरोधिता इत्युक्तिः कस्मिन् काव्ये उपलब्धा? इसका आंसर है ऑप्शन बी किरातार्जुनीये। तो ये था जी सेट 2023 का संस्कृत का पेपर। नमो नमः मित्राणि।